कविना क्रियते। अभावब्रह्मजीव्याः इति सूत्रम् अधीतम्। अतः शब्दार्थः कः? अतः ब्रह्मजीव्याः इति पदत्रयभेदमिदं सूत्रं खलु। तत्र अर्थशब्दार्थः कः? आनन्तर्यम्। किमानन्तर्यमस्ति उच्यते? साधनचतुष्टय अनन्तरं ब्रह्मजिज्ञासा कर्तव्या इति कर्तव्या इति साधनचतुष्टय अनन्तरं तत् कर्तव्यम् इति आनन्तर्यम् सूचयति। आनन्तर्यार्थः अत्र विद्यते। बहवः अर्थाः शब्दस्य भवितुमर्हन्ति, परन्तु अयमेव अर्थः ग्राह्यः इति तत्र भाष्यकृतिः सूचितं वर्तते। अत्र रामानुजाचार्येण प्रकारान्तरेण अर्थशब्दार्थः वर्तितः। स च प्रकारः एवं तत्र ते कथयन्ति कर्मज्ञानानन्तरम् इति कथयन्ति। कर्मज्ञानानन्तरम् इत्युक्तौ एतावत् दूरम् अस्माभिः गन्तव्यं भवति उपासनाकाण्ड अध्ययन अनन्तरम्, अथवा यः मार्गः पूर्वमीमांसायां सूचितः वर्तते अथवा विचारितो वर्तते कर्मणामनुष्ठानविषये, तं सर्वं विषयम् अधीत्य अनन्तरं ब्रह्मजिज्ञासाकार्या इत्यर्थः। ज्ञानमिति उपासना। उपासना इत्युक्तौ तत्र कर्मसु विद्यमाना वाजपेये वा अन्यत्र वा विद्या इति कर्मानुष्ठाने तत्रापि उपासनादिकं विहितं वर्तते। तथा च तत्र कर्मानुष्ठानेन इति वाजपेयादिजन्मकैः यद्यद् लभ्यते तत्सर्वं तत्सर्वम् अग्निहोत्रादिकर्मानुष्ठानेन, अथ च अत्र तत्र यागादिषु विद्यमान उपासनादीनामनुष्ठानेन इति एवं रूपेण एतावत् दूरं तैः वर्ण्यते। विद्या उपासना विद्या विद्या तथा अन्यत्। इदानीं तत्र एतेषां मते एवं शब्दप्रयोगः वर्तते, कर्मज्ञानानन्तरम् इति ते कथयन्ति। कर्मज्ञानानन्तरम् इत्युक्तौ कर्मणाम् अनुष्ठानप्रकारादिकं पूर्वमीमांसायां विचारितं तदनन्तरम् इति। तत्र एते पृच्छन्ति, एतेषां पृच्छा तु एवं वर्तते। तत्र ह्यः भवता एतद् वक्तव्यम् इदानीं पश्यिष्यामि। भवता ह्यः वस्तुतन्त्र पुरुषतन्त्र तत्र एवं वक्तव्यम्। वस्तुतन्त्रं पुरुषतन्त्रम् इत्यत्र एवं तत्र भेदः स्पष्टतया अवगन्तव्यः। वस्तुतन्त्रं ज्ञानम् इति उच्यते, पुरुषतन्त्रं ध्यानम् इति। तत्र वस्तुतन्त्रं means that which is actually directed by vastu. You have absolutely no liberty whatsoever in obtaining this. What is your name? Santu Kumar Panam. Santu Kumar Panam. Santu Kumar Panam. Go with it. इदानीं Santu Kumaram दृष्ट्वा अयं बालः अयं युवा इति वा मम ज्ञानम्। इदानीम् एनं दृष्ट्वा अयं शिशुः इति ज्ञानं सर्वथा न भवितुमर्हति। एनं दृष्ट्वा युवा इति वा बाल इति वा मम ज्ञानं भवितुमर्हति। इदानीम् एतादृशं ज्ञानं तत् नान्यथा भवितुमर्हति, वस्तु यथा तथैव ज्ञानं भवितुमर्हति। वा ज्ञानस्य वस्तुतन्त्रत्वं मया अन्यथा कथञ्चिदपि इमं शिशुत्वेन वा दुःखत्वेन वा धर्तुं शक्यते। अतः ज्ञानविषये अयं कीदृशः इत्युक्तौ अयं पुरुषः अयं वा इत्येवं भवितुमर्हति, नान्यथा। परन्तु ध्यानविषये तु तत्र अस्माभिः बहुत्र एवं क्रियते। विष्णुबुद्धिः इत्यादि ग्रन्थेषु बहुत्र एवं प्रकारेण तत्र शिलायां देवताराधनं क्रियते। शिलायाः आराधनं न क्रियते, परन्तु
देवतायाः शिलायां कथं देवताः याताः इत्युक्तौ तत्र ध्यानम्। अतः तत्तु न वस्तुतः तत् न ज्ञानम् अपि तु ध्यानम्। अतः तत्र एव व्यत्यासः क्रियते। ज्ञाने तु पूर्णतन्त्रत्वं सर्वथा नास्ति, परन्तु उपासनायां ध्याने वा एव इति तदेव भेदः। इदानीं प्रकृतमनुसरामः। तत्र एवं एतैः तत्र पृच्छ्यते किमर्थं क्रियते धर्मशास्त्राध्ययनान्तर्यम् इति रामानुजः। अधशब्दस्य आन्तर्यम् अर्थः इति सम्प्रतिपन्नः, परन्तु किमान्तर्यम् इत्यत्र वर्तते मतभेदः। साधनचतुष्टयसम्पत्त्यान्तर्यम् इति कथयन्ति शङ्करभगवत्पादाः, एते तु कथयन्ति धर्मशास्त्राध्ययनान्तर्यम् कर्मज्ञानम्। तत्र अन्यतरस्य समीचीनत्वनिर्णयाय न्यायविचारः आरभ्यते। इदानीं कर्मज्ञानं विना ब्रह्मणः ज्ञातुं शक्यत्वात् ब्रह्मजिज्ञासा। इदानीं चतुर्था तत्र एतैः विकल्पः प्रदर्श्यते। कर्मज्ञानं विना ब्रह्मज्ञानं न भवितुमर्हति कृत्वा उपजीव्योपजीवकभावः नैव वर्तते इति धिया भवता कर्मज्ञानान्तर्यम् उच्यते। अथवा तत्र अधिकारित्वम् इति उच्यते। इदानीम् उपनीतस्य विवाहे अधिकारः इति तत्र शास्त्रमर्यादाम् अनुलङ्घ्य अस्माभिः अग्रे गन्तव्यम् इति कृत्वा अधिकारित्वप्राप्त्यर्थं पूर्वं कर्मज्ञानम् अपेक्षते इति उच्यते। अथवा तत्र ये न्यायाः अत्र प्रतिपादिताः वर्तन्ते पूर्वमीमांसाशास्त्रे तेषां न्यायानां तत्र विनियोगः भवति इति कृत्वा सौकर्यार्थम् अस्य अध्ययनं भवता दृश्यते। अथवा कर्मणां ज्ञानेन विना कर्मणाम् अनुष्ठानं कर्तुं न पार्यते, अनुष्ठानाय च चित्तशुद्धिः भवति इति कृत्वा चित्तशुद्धिसम्पत्त्यर्थं प्रथमतः कर्मज्ञानं परम्परया अपेक्ष्यते इति भवता उच्यते। इति चतुर्थः भागः क्रियते। किमर्थं कर्मज्ञानान्तर्यं तैः अधीतम्। अनन्तरं कथयन्ति वस्तुतः एतत् कोटिचतुष्टयमपि न युक्तियुक्तं भवति इति तेषां निरसनं क्रियते। आदौ एवं खलु एतैः चिन्तितम् उपजीव्योपजीवकभावः इति तत् नास्ति एव इति कथयन्ति। इदानीं पश्यामः, कर्मज्ञानं विना ब्रह्मणः ज्ञातुं शक्यत्वात् ब्रह्मजिज्ञासनादारभ्य कर्मज्ञानाय पूर्वमीमांसाध्ययनं कर्तव्यम् इति किं रामानुजस्य आशयः? किं वा अज्ञातकर्मणः पुरुषस्य ब्रह्मज्ञानोऽपि ब्रह्मज्ञानेन अधिकारः इति ब्रह्मज्ञान अधिकारसिद्ध्यर्थं कर्मज्ञानाय पूर्वमीमांसाध्ययनं कर्तव्यमिति यद्वा पूर्वमीमांसान्यायानामेव उत्तरमीमांसायां दर्शनात् तदवगमाय पूर्वमीमांसाध्ययनं कर्तव्यम् उत्तरमीमांसाध्ययनं चिकीर्षणा इति। अथवा कर्मभिः सिद्धचित्तस्यैव ब्रह्ममीमांसायाम् अधिकारः इति कृत्वा कर्मकरणार्थं कर्मज्ञानाय पूर्वमीमांसाध्ययनं कर्तव्यमिति इति चतुर्थः विभागः क्रियते। नाद्यः इत्युक्तौ उपजीव्योपजीवकभावः अनयोः नास्ति। यथा एते उदाहरणं प्रयच्छन्ति अयनो इत्यादि सूत्राणाम् अवगमेन विना प्रत्ययानाम् अवगमो न भवितुमर्हति। तद्वत् अत्र उपजीव्योपजीवकभावः नास्ति एव। अतः तेन हेतुना पूर्वमीमांसाध्ययनं कर्तव्यम् इति वक्तुं न शक्यते। अग्रे नेक्स्ट् स्लैड्। माहेश्वरसूत्रं विना अनित्यादिप्रत्याहारज्ञानं तद्वत् नास्ति, न द्वितीयः। ज्योतिष्को पौण्डरीकवाजपेयादिकर्मज्ञानविधुराणामपि ब्रह्मज्ञानसत्त्वा यदि तथा भवति तर्हि ये ब्रह्मज्ञानिनः वर्तन्ते तैः सर्वैः एतेषां कर्मणां ज्ञानम् अपेक्षितम् इति वक्तव्यं भवति। तथा न दृश्यते लोके। ये व्यभिचारसत्त्वादेव तत्र अनयोः उपजीव्योपजीवकभावः नास्ति इति अस्माभिः निर्णयं शक्यते। पूर्वजन्मनि तेषां स्यात् इति वक्तुं शक्यते। किमिति? पूर्वजन्मनि तैः एतत् कर्म कृतं स्यात् इति वक्तुं शक्यते इति भवता उच्यते। तत् सत्यम्। इदानीं तत्र
किमान्तर्यम् अस्माभिः निश्चेतव्यम् इति इदानीं विचारः। पश्यतु, इदानीं यैः तत्र कर्मणाम् अनुष्ठानेन एतद् भवति इति वक्तव्यं चेत् इदानीम् अस्माभिः यत् नियतं पूर्वम् अपेक्ष्यते तद् वक्तव्यं भवति। नियतं यत् पूर्वम् अपेक्ष्यते, कर्मणाम् अनुष्ठानं किमर्थं क्रियते इति अस्माभिः निश्चेतव्यं भवति। इदानीम् एवमपि वक्तुं शक्यते, ये ब्रह्मज्ञानं प्राप्नुवन्ति ते अवश्यं खादन्ति, ते अवश्यं निद्रां कुर्वन्ति। इदानीम् एतेषाम् अपेक्षा अस्ति इति वक्तुं न पार्यते। तद्वत् इदानीं यदनन्तरम् अवश्यं भवति, यद्विना न भवति इति उभयं वक्तव्यं भवति। अत्र एवं भवति, अत्र ये ये कर्मानुष्ठानं कुर्वन्ति तैः अवश्यं लभ्यते इति च वक्तव्यं भवति। यदि भवता एवम् उच्यते, अन्वयसहचारः इष्यते, तर्हि ये एतत् कुर्वन्ति ते अवश्यं प्राप्नुवन्ति, ये च नैतत् कुर्वन्ति ते अवश्यं न प्राप्नुवन्ति इति वक्तव्यम्। यदि अनयोः साहचर्यं सिद्धं तर्हि सिद्धे साहचर्ये व्याप्तव्याप्तभावे पूर्वजन्मनि गतम् इति वक्तुं पार्यते। इदानीं साहचर्यं तु अन्यत्र सिद्ध्यति, अतः तं परित्यज्य अत्र अस्माभिः वक्तुं न पार्यते। व्यभिचारश्च दृश्यते। ज्ञातम्? ये इदानीं न कुर्वन्ति तदेव अहं कथयामि। इदानीं पश्यतु, इदानीं ये अस्मिन् जन्मनि विधुराः तत् तैः पूर्वं कृतम् इति भवता वक्तुं पार्यते, परन्तु तत् कदा निर्णीयते? एवं साहचर्ये निश्चिते एवम् अस्माभिः वक्तुं शक्यते। यथा मङ्गलवादे अस्माभिः क्रियते तदेव अस्माभिः उच्यते। तत्र मङ्गलवादे तावत् अनयोः कार्यकारणभावः सिद्धः, सिद्धे कार्यकारणभावे एवं व्यवस्थापयितुं शक्यते। व्यभिचारवारणार्थं तदपि सिद्धे कार्यकारणभावे व्यभिचारवारणार्थं कर्तुं शक्यते। ज्ञातम्? असिद्धे तु कार्यकारणभावे एवं न भवति। एतावत् सिद्धे कार्यकारणभावे इति तत्र कार्यकारणभावसिद्ध्यर्थमेव इदानीं यत् सिद्धौ यद्भवति यदभावे यद् न भवति इति कुत्र दृश्यते इति अस्माभिः प्रथमतः अवगन्तव्यम्। ज्ञातम्? तत्रैव बहवः विचाराः अग्रे भवितुमर्हन्ति। इदानीम् अहं एतावता सिद्धे कार्यकारणभावे एवम् अस्माभिः कल्पना कर्तुं पार्यते। इदानीं कार्यकारणभावः न सिद्धः, अन्यत्र सिद्ध्यति इति मया प्रदर्श्यते। अथ च ये कर्मानुष्ठानं कृतवन्तः पुनश्च ब्रह्मज्ञानं तथा प्राप्तवन्तः तत्र कार्यकारणभावः सिद्धः। अरे यत्र व्यभिचारः दृश्यते तत् मया प्रदर्श्यते। एतैः बहुधा आचरितं तैः न प्राप्तं। ज्ञातम्? केवलं कर्मानुष्ठाने नैव लभ्यते प्रथमतः ज्ञानं। ये कर्मानुष्ठानं जन्मनः आरभ्य कृतवन्तः तेभ्यः अपि न लब्धः, तेभ्यः अपि ब्रह्मजिज्ञासा नोत्पन्ना। जिज्ञासायामुदितायां ज्ञानं भवति, केवलं कर्मानुष्ठाने न भवति। प्रथमतः एतत् ज्ञातव्यम्। जिज्ञासायामुदितायां विचारे च क्रियमाणे ब्रह्मज्ञानं लभ्यते। ज्ञातम्? इदानीं कर्मणां विनियोगः कुत्र भवति इत्युक्तौ साक्षात् ब्रह्मजिज्ञासायां विनियोगः अथवा ब्रह्मज्ञाने विनियोगः इति कथं त्वया अवगम्यते? ये बहवः कर्मानुष्ठानं कुर्वन्ति तेषां जिज्ञासा नैव उत्पन्ना इति मया ज्ञायते। लोके तेषां नैव स्नानप्राप्तिरपि अस्ति इति व्यभिचारः एते दृश्यते। स्थिते च व्यभिचारे कथं वा अनयोः साहचर्यम्? अथ च कर्मणां फलं किम् इत्यत्रापि न वयं प्रमाणभूताः, शास्त्रं प्रमाणम्। ज्ञातम्? कर्मणां फलं ये तत्र कर्मज्ञानम् अपेक्षते इति कथयन्ति तेपि शास्त्रमाधारीकृत्य तत्र कर्मज्ञानम् अपेक्षते इति कथयन्ति। कर्मणां फलं किं, कथम् अत्र विनियोगः इत्यत्रापि शास्त्रं प्रमाणम्। तत्र शास्त्रं कथयति ब्रह्मजिज्ञासोत्पादने कर्मणां विनियोगः इति। तमेतं वेदावचनेन ब्राह्मणा विविदिषन्ति इति वर्तते। श्रुतम्?
तमेकं वेदानुवचनेन ब्राह्मणा विदिशन्ति यज्ञेन दानेन तपसा अनाशकेन इति वाक्यम्। तथा च विविदिशन्ति इति अत्र प्रयोगः वर्तते। तथा च जिज्ञासोत्पादने कर्मणां विनियोगः इति अवगम्यते। उत्पन्नायां जिज्ञासायाम् अनन्तरं विचारेण ज्ञानम् इति प्रक्रिया। तथा च केवलं कर्मानुष्ठानेन एव अतः कर्मज्ञानम् इति यैः उच्यते तैरपि एवम् अभिप्रायेण उच्यते। जिज्ञासोत्पत्तिश्च कथं भवति इत्यादि विषये चिन्ता विधीयते। प्रथमतः अनयोः उपजीव्योपजीविकभावः नास्ति। व्यभिचारदर्शनात् तदेव व्यभिचारः दर्शितः विदुराणामपि ब्रह्मज्ञानसत्त्वात्। द्वितीयः ब्रह्मज्ञान कर्मज्ञानयोः अधिकारभावः अपि नास्ति। यथा उपनीतस्यैव अस्मिन् संस्कारे विनियोगः तथा अत्र नास्ति, अधिकारभावोऽपि नास्ति। तत्सिद्ध्यर्थं कर्मानुष्ठानं कर्मज्ञानं इत्यपि। तृतीयः पक्षः तावत् परिज्ञाने सुलभता स्यात्, सौलभ्यं स्यात्, तत्र विनियुक्तानां न्यायानाम् अत्र विनियोगः भवति, तदर्थं तत्कार्यम् इति यदि भवता वक्तुम् इष्येत तर्हि अन्यत्र एतदपेक्षया यत्र सौकर्यं स्यात् तदध्ययनं खलु वक्तव्यं भवति। वस्तुतः मीमांसान्यायानां सञ्चारः क्वचित् भवति। तदपेक्षया न्यायशास्त्रेषु ये पदार्थाः वर्णिताः तेषां तु विनियोगः अत्र बहुधा भवति इति कृत्वा एतत् खलु वक्तव्यं भवति पूर्वाध्येयत्वेन इति सपक्षः अपि निराक्रियते, न तृतीयः। तथा द्वे अन्वयव्यतिरेक अनुमानादिपदार्थानां तर्कशास्त्रे दृष्टानामेव वेदान्तशास्त्रे दर्शनेन तज्ज्ञानार्थं तर्कशास्त्रस्यापि अध्येयत्वेन अर्थशब्दस्य तर्कशास्त्राध्ययनान्तर्गतम् इति वक्तव्यत्वात् न च यशिकाभक्तिः। विना तर्कादिशास्त्राध्ययनं बहूनां वेदान्तशास्त्राध्ययने लब्धब्रह्मज्ञानानां सत्त्वात् इति कथयति। तत्रापि विचारः प्रदर्श्यते। अथ च प्रबलतरतर्कादिशास्त्रान्तर एतयोः वर्तते खलु विवेकचूडामणौ अधीतं वा? विवेकचूडामणौ बहु शास्त्राध्ययनं चित्तविक्षेपकार्यं शास्त्रव्याख्यानकौशलं वाग्वैखरी मुक्तये वैदुष्यं विदुषान्तरे मुक्तये मुक्तये अन्यं तत्र विक्षेपकारणम् इति वर्तते। चित्तभ्रमणकारणं चित्तभ्रमणकारणं शब्दशास्त्रं महाजालं शब्दशास्त्रं महाजालं चित्तभ्रमणकारणं तदेव अत्र कथयति। पिशाची नहीं एतत् वस्तुतः सत्यं। महान्तः विद्वांसः आसन् न्यायशास्त्रे। तत्र मया कदाचित् परीक्षा दीयमाना आसीत् तेनालीप्रदेशे गत्वा वेदान्तपरीक्षा। तदानीं ते अकथयन् महान्तः विद्वांसः ते अकथयन् प्रायः तत्र 70 वयस्काः तैः उक्तम् एतावत् कालपर्यन्तं मया इदं केवलं व्यर्थीकृतं न्यायशास्त्ररचनेन एतेषां वेदान्तवाक्यानाम् अध्ययनं पूर्वमेव मया कर्तव्यमासीत्, येन वा प्रयोजनं महद् अभविष्यत्। इदानीं तु मया एकैव सम्पूर्णः कालः यापितः इति तत्र तद्वत् एते कथयन्ति। प्रबलतरतर्कादिशास्त्रान्तरवासनापिशाचीन्द्र यः भवता पृष्टं खलु वस्तुतः एतदेव विपरीतवासना इति एतदेव। अहं दुःखी इति यद्यपि वस्तुतः शरीरात् भेदः स्पष्टः, इन्द्रियेभ्यः भेदश्च स्पष्टः, अथापि एतादृशव्यामोहः वर्तते। व्यामोहेन च अयं सर्वदा दुःखी अहं पीडितः अनेन इत्येवं रूपेणैव सर्वदा चिन्तयति।
एतादृशविपरीतवासनायाः अपगमः यावता शिवोऽहं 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 शिवोऽहम् इति भावना न भवति तावता न भविष्यति। अत एव तत्र निधिध्यासनं विधीयते। विपरीतवासना पिशाचीग्रासः इति उक्तं खलु, तदेव अयम् अभिप्रायः। युक्त्या यद्यपि नाहम् एतादृशः इति स्पष्टं बहूनामेव वर्तते खलु अद्यत्वे विमानयानादिषु एर्पोर्ट् इत्यादि अथ वीथ्यामपि पश्यतु सर्वत्र पानम् अथ च कास्मेटिक्स् इति किमर्थं शरीरे अभ्यासः। मया एवम् अन्ये मां पश्यन्तु, अन्ये पश्यन्ति न वा इति न ज्ञायते, अन्यः मां पश्यति तद्दृष्ट्या अहम् एवं भवेयम् इति भावनया भावितः अयं बहुत्र गत्वा एवं करोति। अथ च दुःखेन पीडितः सन् आत्मानं विस्मर्तुमिच्छति, तेन पातुमिच्छति खलु। अतः शरीरादः भिन्नः, इन्द्रियेभ्यश्च भिन्नः, एते बुद्धिगताः धर्माः इति यदि स्पष्टा प्रतीतिः स्यात् तर्हि एतादृशदुःखेन ग्रस्तो न भवेत्। तत्र एतादृशपिशाचीग्रासः इति भवतु समीचीनतया प्रयुक्तः। तदेव विपरीतवासना इत्युक्ते शिवोऽहं शिवोऽहं निर्मलः शान्तो इति भावना यदि भवति तर्हि तत् अनुभवारूपो भवति। विपरीतभावना निरासः। बहुवारं श्रुतवेदान्तश्रवणानामपि अलब्धज्ञानानां बहूनां तत्त्वात् वेदवेदाङ्गाध्ययनादेव अर्थावबोधेनात् आपादप्रतिपन्नं ब्रह्मज्ञानस्य वेदान्तशास्त्राध्ययनं सुकरणं कृत्वा ब्रह्मजिज्ञासो वेदवेदाङ्गाध्ययनस्य अर्थसहितस्य आवश्यकत्वस्य उभयसम्प्रतिपन्नं एतत्तु अस्माभिः अङ्गीक्रियते। वेदवेदाङ्गाध्ययनम् अपेक्ष्यते। यावता मन्त्राणां परिज्ञानं न भवति तावता तथाबोधः नैव भवितुमर्हति। परन्तु धर्मशास्त्राध्ययनं पूर्वमीमांसाशास्त्राध्ययनं कर्तव्यम् इति तु न उभयसम्भवम् इति प्रतिपादयति। न चतुर्थः। चतुर्थः पक्षः कः? तत्र एतैः उक्तं तत्र कर्मणां ज्ञानेन विना कर्मणामनुष्ठानं न भवति, कर्मणामनुष्ठानेन विना चित्तशुद्धिः न भवति, चित्तशुद्धिं विना ब्रह्मजिज्ञासा नोदेति, ब्रह्मजिज्ञासया विना ब्रह्मविचारः न भवति, विचारमन्तरा ज्ञानं न भवति इति प्रक्रियामनुसृत्य तत्र कर्मज्ञानम् अपेक्षते इति भवता यदि प्रतिपादितुमिष्यते तदा मया वक्ष्यते अत्र तु नास्ति विप्रतिपत्तिः। कर्मणां विविदिशोत्पत्तौ हेतुत्वं मया अङ्गीक्रियते श्रुत्युक्तरीत्या समेतं वेदावचयनं ब्रह्मणा विविदिशति। परन्तु विविदिशोत्पत्तिः पूर्वमीमांसाध्ययनेन भवति इति वक्तुं न शक्यते, कर्मणाम् अनुष्ठानेन भवति। कर्मणाम् अनुष्ठानेन विविदिशोत्पत्तिः भवति इति श्रुतिवचनं। यज्ञेन इत्युक्तौ यज्ञानुष्ठानेन इत्यर्थः, तद् यज्ञपरिज्ञानेन इति। यज्ञानुष्ठानेन विविदिशोत्पत्तिः विविदिशायां सत्यां विचारे प्रवर्तेत इति कृत्वा तत्र विनियोगः इष्यते। परन्तु तत्र पूर्वकर्मज्ञानानन्तरम् इति भवता प्रतिपाद्यरीत्या पूर्वमीमांसाध्ययनम् अपेक्षते इति वक्तुं न पार्यते। कर्मणाम् अनुष्ठानं तु एतत् शास्त्र अध्ययनेनैव भवति इति वक्तुं न शक्यते। तत्र पूर्वं ये आचार्याः कर्म कृतवन्तः तैः सह अहं भवामि, तैः यथा अनुष्ठीयते तथा मया अनुष्ठीयते। पूर्वमीमांसाध्ययनेन यत् फलं कर्मानुष्ठानप्रकारपरिज्ञानं तत्तु मया अन्येषाम् अनुष्ठानेन अन्येषां बोधनेन मया ग्रहीतुं शक्यते। गृहीता, परन्तु अनेन अध्ययनेन इति नियमः न स्यात्। अनुष्ठानफलं तु भवति, अनुष्ठानेन फलं, परन्तु अनुष्ठानम् इति प्रकारान्तरेण मया कर्तुं पार्यते तर्हि मया अवश्यं कर्तव्यम् इति नियमो नास्ति। एतस्य यत् फलं
एतच्च प्रकारान्तरेण यदि कर्तुं पार्यते तर्हि मम निर्बन्धः नापेक्षितः। शास्त्रोल्लङ्घनमपि न जातं, शास्त्रमर्यादा परिपालिता, मया कर्तुं पार्यते इति आयाति। तमेकं वेदानुगुणेन ब्राह्मणाः विदन्ति इत्यनेन प्रधानान्तेन श्रुतेः न ब्रह्मजिज्ञासुना पूर्वमीमांसार्थेन कर्तव्यं पूर्वमीमांसार्थेन पूर्वमेव तस्य ब्रह्मजिज्ञासायाः जातत्वात् न च पूर्वमीमांसार्थेन विना न कर्मज्ञानं कर्मज्ञानं विना न कर्माचरणं कर्माचरणं विना न चित्तशुद्धिं विना न ब्रह्मजिज्ञासायाः कर्तव्यः इति पूर्वमीमांसार्थेन रहितस्य इति न वाच्यम्। अधीत स्वाध्यायेन मीमांसाशास्त्र वासना शून्येनापि परोपदिष्टविषया कृतनिष्कामकर्मणा चित्तशुद्धेः लभ्यमानत्वात् न व्यनधीतवेदस्य अनधीतमीमांसाशास्त्रस्य ज्योतिष्टोमादौ नास्तिकाः इति वक्तुं शक्यते। अथवा अनन्तरं कथयति न व्यनधीतवेदस्येव ज्ञायते वा? ज्योतिष्टोमादौ कर्मणाम् अनुष्ठाने अनधीतमीमांसाशास्त्रस्य कर्मणाम् अनुष्ठाने नास्ति अधिकारः इति वक्तुं नैव पार्यते। अद्यत्वे बहवः ये वर्तन्ते मीमांसाशास्त्रं नैव पठन्ति, परन्तु कर्मानुष्ठानं तु कुर्वन्ति। अतः एवं वक्तुं न शक्यते, नास्ति अधिकारः इति वक्तुं न शक्यते। भवत्वा पूर्वमीमांसाध्ययन शून्यस्य कर्मसु अनधिकारः यथा एतैः उक्तम् एवमुक्त्वा भवतु मम नास्ति अग्रे तस्माकं कापि क्षतिः येन केनापि उपदिष्टेन व्यदिष्टविधिना इदानीं कथयन्ति एवं भवतु। इदानीं केवलम् अस्माभिः पर्यालोच्यते येन केनापि प्रदिष्टविधिना तस्य जिज्ञासा उत्पन्ना। जिज्ञासोत्पत्तौ विचारः येन केनापि प्रदिष्टविधिना कस्य जिज्ञासा उत्पन्ना इति स्वीकुर्मः। पूर्वजन्मनि यद्वा तद्वा भवतु विषादस्तमति न्याये तत्र कथयते समासः इति विषयत्र संगति यदि तत्र कर्मधारयः स्वीक्रियते तर्हि तत्र शूद्रस्यापि वेदाध्ययन अधिकारित्वं कल्पनीयम्। केन प्रसंगेन रचिते यदा मीमांसाशास्त्र अध्ययनं क्रियते तदैव यागे अधिकारः, अन्यथा नास्ति। यदि मीमांसाशास्त्र अध्ययनं न क्रियते कथं तस्य यागे अधिकारः क्रियते अथवा यदि क्रियते शास्त्रविरुद्धं भवति खलु। इदानीं कः प्रश्नः भवति? पूर्वमुक्तं यत् तत्र अस्माभिः एतावता उक्तो विषयः कर्मज्ञानं विनापि कर्मानुष्ठानं कर्तुं शक्यते इति। तत्र मीमांसाशास्त्र अध्ययनेन विनापि कर्मानुष्ठानं कर्तुं पार्यते इति इदानीं सिद्धान्तः। तत्र विरोधो नास्ति। त्वया उक्तस्थलेपि तत्र तेन इदानीम् एतत् कर्म कर्तव्यं चेत् तेन मीमांसाशास्त्रं नास्ति चेत् कथं कर्तुं पार्यते इति खलु प्रश्नः। तत्र कथयति यत् शूद्रस्यापि वेदाध्ययन अधिकारित्वं कल्पनीयम्। अध्ययन अधिकारित्वं अध्ययनं करणीयम् अनन्तरमेव यागः। तथा नास्ति, तेन यागः अनुष्ठेयः तावदेव। तत्र इदानीं नैव तत्र श्रुतिबलात् अध्ययनाधिकारित्वमपि कल्पितं। निषादस्थपतिं याजयेत् तत्र निषादश्चासौ स्थपति निषादस्थपति सा याजयेत्, परन्तु तया तु तेन तु याजनं नैव सम्भवति अनधीतवेदकत्वात्। तर्हि श्रुत्या वेदाधिकारित्वमपि तस्य कल्पनीयम्। अन्यथा अधिकार वाक्यम् अनर्थकं स्यात् इति प्रतिपादितमस्ति। अतः कर्म करणीयं चेत् वेदाध्ययनम् आवश्यकमेव इति तेन सूच्यते। नहीं तत्र इदानीं पश्यतु, कर्म कर्तुम् इदानीमपि अस्माकं वेदाध्ययने इत्युक्तौ मन्त्राध्ययने नास्ति उत्पत्तिः। मीमांसाशास्त्र अध्ययने एव इदानीं उत्पत्तिः। शास्त्रविचारे पश्यतु, इदानीं कर्मसु मन्त्राणां विनियोगः भवति। यावता मन्त्राणां परिज्ञानं न भवति तावता कर्मानुष्ठातुं न शक्यते इति तु सिद्धम्।
सिद्धं परन्तु तत्र मीमांसाशास्त्राध्ययनं कर्तव्यं न वा इत्यत्र इदानीं विचारः प्रवर्त्यते। इदानीं मीमांसाशास्त्राध्ययनेन विना एतत् भवितुमर्हति इति लोकसिद्धोऽयं विषयः एतत्तु शास्त्रपर्यन्तं गन्तव्यं नास्ति। अतो तर्हि वेदाः यदि ज्ञातव्यः तर्हि वेदाङ्गाः अध्येतव्यः, तर्हि वेदाङ्गेषु अन्तर्भवति। किम् अन्तर्भवति? मीमांसाशास्त्रं कथम् अन्तर्भवति? न भवतु। इदानीं श्रुतौ कुत्र वर्तते? श्रुतौ षडङ्गानां निर्देशः तेन केवलं परापरविद्या व्याकरणं निरुक्तं छन्दो ज्योतिषविद्या शिक्षाकल्पो व्याकरणं छन्दो ज्योतिषं इदानीं पश्यामः। तथा च अन्ततो गत्वा यदि कथयन्ति कथञ्चिदपि अनेन पुरुषेण इदानीं ब्रह्मजिज्ञासा लब्धा केनापि दृष्टविधिना तस्य उपलभ्यते। भवदुक्तरीत्या यदि अधशब्दार्थः वर्ण्येत तर्हि तेनापि पूर्वमीमांसाशास्त्राध्ययनेन विना अत्र ब्रह्मशास्त्रविचारः कर्तुं न पार्यते इति ध्यायाति। अतः कथयन्ति एते हि नीरेरर्थे सति नीरलाभाय कोपः करणीयः। नीरेरर्थे इत्युक्तौ ब्रह्मजिज्ञासायां लब्धायाम् इत्यर्थः। यावानर्थोरपाने सर्वदा सम्पूर्णो तत्र नीरलाभाय कोपः करणीयः। तस्मात् कर्मजिज्ञासुनैव मीमांसाशास्त्रं एतव्यं, ब्रह्मजिज्ञासुना तु वेदान्तशास्त्रम् अध्येतव्यं। यथा श्रद्धसाधुज्ञासुना पदार्थजिज्ञासुना तर्कशास्त्रं तद्वत् इति अग्रे। इदानीं सः प्रत्युत्तरं वक्ति मया त्वया समीचीनतया निगृहीतः इति कृत्वा सः पुनः विचारम् आरभते। ननु ब्रह्मजिज्ञासना कर्मशास्त्राध्ययनानन्तरं कर्मज्ञाने मीमांसा कर्तव्या इति न वयं कुर्मः। किं तर्हि ब्रह्मजिज्ञासना कर्मशास्त्राध्ययनं कर्तव्यं, ततः कर्मज्ञाने लभ्ये सति तस्य ब्रह्मजिज्ञासा जायते, तेन च उत्पन्नब्रह्मजिज्ञासेन ब्रह्ममीमांसा कर्तव्या इति कुर्मः। अतो न दोषः इति चेत् ज्ञातं वा? इदानीं तत्र एवमायाति इति खलु कथञ्चिदपि यस्य कस्यापि पुरुषस्य ब्रह्मजिज्ञासा उत्पन्ना इत्युक्तौ तेन इदं कर्तव्यम् इति मया रोचते। यथा वानेन पूर्वजन्मनि कर्मानुष्ठानं कृतम्, इदानीम् आजन्मनः तस्य ब्रह्मजिज्ञासा वर्तते इति स्वीकुर्मः। तं प्रति वयं न कथयामः इत्युक्तौ तदानीम् उच्यते भवता तावत् एवं प्रतिपादितं सामान्यप्रक्रिया कर्मज्ञानानन्तरम् इति भवता वर्णितो वर्तते अर्थः। तत्र इदानीं पुनः अस्माकं विपृच्छति वर्तते एव। इदानीं पश्यतु, न हि कर्मज्ञानलाभादेव ब्रह्मजिज्ञासा जायते, कर्मज्ञानानन्तरम् इत्युक्तं भागते, किन्तु निष्कामकर्मानुष्ठानद्वारा चित्तशुद्धिलाभः इति शास्त्रमर्यादा। वेदं यज्ञेन विविदिशन्ति इत्यत्र तत्र केवलं ज्ञानादीति न, परन्तु अनुष्ठानादि इत्येव अस्माभिः ज्ञातव्यं भवति। यावता अयमर्थः न स्वीक्रियते तावता तत्र अनुष्ठानशास्त्रं व्यर्थं स्यात्। केवलं ज्ञानेन इति न, अनुष्ठानद्वारा इत्येव वक्तव्यम्। अनुष्ठानमपि निष्कामकर्मानुष्ठानद्वारा इति वक्तव्यं। यावता तद्विशेषणं न दीयेत तावता अत्र विनियोगः न भवति। तत्कर्मणः यत् फलं च अस्माभिः इष्टं तदेव लभ्यते। निष्कामकर्मानुष्ठानेन चित्तशुद्धिः भवति इति शास्त्रमर्यादा। न हि कर्माणि ज्ञानमात्राण्येव चित्तशुद्धिं जनयन्ति तथा इति सर्वस्यापि विषयार्थस्य वसन्तेरस्ते बुद्ध्या एता इत्यादेः आनन्दस्य प्रसङ्गाः अर्थावबोधसहिताः
स्वाध्यायार्थेन एव कर्माणि ज्ञातानि कर्मकास्त्यानार्थस्य कर्मज्ञानाय हेतुना शास्त्रं कृतं किन्तु अनुष्ठानमिति प्रदर्शनः एवं च तथादिमायातं विजस्य तावत् उपनीतस्य अर्थज्ञानपूर्वकं साङ्गवेदाध्ययनं ततः मीमांसाध्ययनं पश्चात् कर्म तदुपरिचितशुद्धौ सत्यां ब्रह्मजिज्ञासोदयेन वेदान्तशास्त्राध्ययन इति क्रमः एव अथातो कर्मजिज्ञासा इत्यस्य असहस्य वेदाध्ययनान्तर्गतः अस्ति वेदाध्ययन येन विना वेदाध्ययनमान्तर्यं तत्र इदानीं किमान्तर्यम् इति इदानीं वयं पश्यामः सः एतावता किमायाः युष्मदुःखपक्षः न सङ्गच्छते इति एतावता इदानीं भवदुःखपक्षः कथं सङ्गच्छते इति वक्तव्यं खलु इदानीम् अग्रे ननु भवतु रामानुजोक्तो सः दुष्टः भवतु कर्मज्ञानान्तरमिति यः वर्गः सः दुष्टः अस्ति कथं पुनः शङ्करोक्तोऽर्थः भवेत् अपङ्कः इति चेत् समाजमुपत्ते न च ब्रह्मज्ञातोदयान्तर्यं महदर्थः इति वक्तव्यं वाच्यं ब्रह्मजिज्ञासुरेव ब्रह्ममीमांसायां प्रवर्तते इदानीं तत्र अपरिहृतार्थायां ब्रह्मजिज्ञासोदयानन्तरं ब्रह्मविचारः कर्तव्यः इति चेत् मुक्तः अभिधेतु यस्य आकर्षणात् अर्थः न लभ्यते स एव व्याख्या भवति नो चेत् अर्थः स्यात् अतः तस्य तु अवचनादिविशिष्टत्वेन तत्र एव अथातो कर्मजिज्ञासा इत्यत्रापि अधरस्य कर्मजिज्ञासान्तर्यम् इत्यर्थः नाहि कर्मानुष्ठानान्तर्यम् अर्थः इति वाच्यं कर्मणापि कृतकर्मणामपि केषाञ्चित् चित्तशुद्ध्यन्वयेन कर्मानुष्ठानान्तरं ब्रह्ममीमांसायाः कर्तव्यत्वम् असिद्धेः अग्रे इदानीं यदा समाधिसम्पत्तिरूपायां चित्तशुद्धौ सत्यां वेदान्तशास्त्राध्ययनं कर्तव्यम् इति स्थापितम् तत्र समाधिगुणसम्पत्तौ सत्यां तेन च चित्तशुद्धौ सत्यां वेदान्ताध्ययनं कर्तव्यम् इति आयाति इदानीं तत्र कुत्र इदानीं विधिः कुत्र चित्तशुद्धौ सत्यामेव कर्तव्यम् इत्यत्र विधिरेव चित्तशुद्धौ सत्यां वेदान्तशास्त्रस्यैव अध्ययनं कर्तव्यम् इत्यत्र विधिरेव अथवा वेदान्तशास्त्रस्य अध्ययनम् अवश्यं कर्तव्यमेव only when you say where is only Vedanta Shastra only after the mind is refined or after the mind is refined only through this text or only this so this three stages are iti tatra idani chintyate tatra itto tatra vidihi vividho bhavati नियमविधि परिसंख्यानिधि अपरोविधि पक्षति अपरोविधि नियमविधि होति गृह अपरोविधि नियमविधि परिसंख्यानिधि होति नियमम् अप्रियमण रचनामतस्य सुविधो इति एकमस्ति सुविधि आदते सुविधा यदि गृहविधि आगे
व्रीहि नवहति इत्युक्ते नैव न बिभवामि कुत्र नैवविधिः भवति प्रकारान्तरेण यत्र भवति खलु प्रकारान्तरेण यत्र फलं भवितुं भवति तत्र नियमः भवति नियमविधिपरिणत्यादिभ्योः को भेदः तत्र नियमविधौ विधि अनन्तरं फलं उपयोजयति परिसङ्गेन आदौ फलं ततः परं विधि फलम् अनन्तरं विधिः तर्हि विधेः वैयत् नियमविधौ आदौ विधि मोक्षे आयाति विधि आदौ ततः परं तत् फलम् अनुभूयते नियमविधौ नियमस्य नियमः न भवति परिसङ्गेन आदौ परित्यागः अपरं विरुद्धं परित्यागः ज्ञातविधिः परित्यागः परित्यागः पञ्चमजनः वक्यः इति उच्यते एतत् पञ्चमनिश्चित्य अन्यत्र न भक्तव्यम् इति ज्ञानम् अनेनैव भवति खलु तत्र निवृत्तिः इदानीं तत्र कुत्र नियमः इति इदानीं विचारः क्रियते चित्तशुद्धौ सत्यामेव वेदान्तशास्त्राध्ययनं कर्तव्यम् इति नियमः किं वा चित्तशुद्धौ सत्यां वेदान्तशास्त्राध्ययनमेव कर्तव्यम् इति वा किमत्र चित्तशुद्धौ सत्यां वेदान्तशास्त्राध्ययनं कर्तव्यमेव इति वा एव सत्यमेव वेदान्तसत्यमेव चित्तशुद्धौ सत्यामेव कचायं नियमविधिः किन्तु अपूर्वविधेव इति वाच्यम् ब्रह्मजिज्ञासोः ब्रह्मज्ञानार्थं ब्रह्मप्रतिपादकवेदान्तशास्त्राध्ययनस्य प्राप्तत्वेन अपूर्वविधित्वात् वस्तुतः तदेव एतत् वाक्यम् आत्मा वा द्रष्टव्यो मन्तव्यो इत्यादयः इति एतद् वाक्यं किमर्थम् अपूर्वविधिपरं वा नियमविधिपरं वा परिसंख्याविधिपरं वा आदौ विधिवाक्यम् एतत् विधिवाक्यमेव समीप्रत्ययः द्रष्टव्यः श्रोतव्यो मन्तव्यो चिन्तातव्यः इति तत्र कीदृशो विधिः अत्र विधीयते इति तत्र विचारः बहुधा प्रवर्तितः नियमविधिः इति उच्यते केचन कथयन्ति अपूर्वविधिः केचन नियमविधिः केचन परिसंख्याविधिः कथयन्ति परन्तु अत्र गत्वा विधिरेव नास्ति इति पक्षः छाया इति पक्षः वर्तते भवतु इदानीं यैः तत्र नियमविधिः उच्यते तैः तत्र स्थलत्रये नियमविधिः अन्विष्यते चित्तशुद्धौ सत्यामेव विचारः कर्तव्यः चित्तशुद्धौ सत्यां वेदान्तग्रन्थाध्ययनमूलकमेव इदं ज्ञानं भवतु इति एतदर्थं नियमः वेदान्तवाक्यानामेव अध्ययनं कर्तव्यम् इत्यत्रापि तत्र नियमविधिः अन्विष्यते एतत् कर्तव्यमेव इत्यत्रापि नियमनं भवति इति अन्विष्यते अदेव एतत् कथयन्ति त्रिविधोक्तोऽयं नियमः पूर्वादिवाक्यैः अभ्युपगतेव तदेव चित्तशुद्धिरहितानां न वेदान्तशास्त्रे अधिकारः कथञ्चित् कुतूहलितया प्रवृत्तानामपि तेषां ब्रह्मसाक्षात्कारान्वयस्य शुद्धचित्तानामपि अनधीतवेदान्तशास्त्राणां प्रबोधनविरोधयादिग्रन्थाध्येतॄणां तत्त्वज्ञानाभावश्च। इदानीम् अग्रे एवं प्रश्नः भवितुमर्हति इदानीं तेन किं कृतं तत्र भवन्मतस्य समर्थनं कथं क्रियते इदानीं तत्र शमदमादिसम्पत्त्यनन्तरमेव इत्यत्र किं वाक्यं प्रमाणं तत्र अन्वयव्यतिरेकम् कथं प्रदर्श्यते इति इदानीम् अग्रे ननु समाधिसाधनसम्पन्ने एव ब्रह्मज्ञाने अधिकरोतु इत्यत्र श्रुतिप्रमाणाभावात् अयुक्तः शास्त्रोक्तार्थः
शांतोदांत उपरत स्थितिक्षु श्रद्धावित्त समाहितो तृतीय वा चतुर्थे अथवा छांदोग्य श्रद्धावित्तः इति पदप्रयोगः श्रद्धावित्तः श्रद्धावित्तः इति शब्दप्रयोगः श्रद्धावित्तं गुणं यस्य सः एवं वा श्रद्धानिष्ठा एवं वक्तुं शक्यते श्रद्धावित्तं गुणं यस्य सः यदा तपोनिधिः एवं श्रद्धावित्तः तत्तदिव पामराणाम् आहिंसन्यं धनं विदुषाम् एतद्धनम् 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 इति बहवः तत्र रता भवन्ति तद्धनप्राप्तये अतः क्वचित् उच्यते तत्तदिव पामराणाम् आहिंसन्यं धनं विदुषाम् विद्वांसः किं कुर्वन्ति इत्युक्तौ आहिंसन्यमेव धनम् अन्वानाः गच्छन्ति being non-possessive is the greatest wealth. huh? This is a great wealth. It is the wealth. आहिंसन्यम् अस्य एतत् धनम् अस्य मीमांसाशास्त्रं धनम् अस्य वेदान्तशास्त्रं धनम् अस्य इंजीनियरिंग धनम् अस्य मैथमेटिक्स धनम् अस्य गृहं धनम् अस्य BMW कार अस्य सङ्गीतं धनम् इति अस्य स्विट्जर्लैंड मध्ये गृहं धनम् इत्येवं बहवः मन्यन्ते लोके तदानीं उच्यते तत्तदिव पामराणाम् आहिंसन्यं धनम् इट्स् अ वेरी इंटरेस्टिंग बुक पामराणां किं तत्तदिव पामराणां तत्तदिव अन्यदन्यत् वस्तु आहिंसन्यं धनं विदुषाम् कुत्र अस्ति कोहितुमया दत्तं प्रायः विवेकचूडामणिः अन्यत्र वा व्याख्याने सम्पूर्णं वाक्यं अस्माभिः वदति पूर्वं इदानीं तत्र ऑन डिजायर इति एकं पुस्तकं 360 पेजेस् वा वर्तते recent he analyzes various kinds of desires, instrumental desire, that desire, this desire. So finally, he comes to the conclusion, this fellow, almost what we say in Vedanta, absolutely. So can there be any end point for this? Desirelessness is the end of desire. So that is the, after all, by fulfilling desire, we want to feel happy, right? No question of why you want to be happy, then you are a fool. So that nobody questions, because it is taken for granted. Okay? So why do you want to go to school? Why do you want to study? Why do you want to have this car? Why do you want to this? Why do you want to? We can keep questioning. But why do you want to be happy? No, there is no answer to that. Okay? There is no answer. It is taken for granted that everyone wants to be happy, right? There is no question of why there. லெட்டர் எழுதும்போது இங்க யாரும் சௌக்கியம் ஏன் சௌக்கியம் கேட்க No, because that's a natural state. Natural state. அதனால so this is taken for granted. So that is what he is saying. So reaching a state where you do not have desires, where you do
not have. The moment you have anyway, you are trapped. So this is something which has to be sort of gained. That Atmanyev Atmana Tushtastra, there Shankara commented very interesting rights. Rajahati Yada Kaman Sarva Kamana, when he gives up all desires, how can he be happy? Tushti Abhava. Tushti Abhava. Unnata Pramatta Pravritti. He becomes like a madman. Correct. Because what our example is, usually our experience is by fulfilling a certain desire, you become happy. But then there is a beautiful analysis that has been done by Vidyaraka. No doubt, I have absolutely no objection in yourself making the statement that by fulfilling desire you are becoming happy. But let us analyze further. What actually makes you happy? That's where you have to, whether it is the fulfillment of desire or something else. So the issue is that has been beautifully analyzed, and then he finally says, so it is not essentially because this was fulfilled, but you returned back to yourself not being pegged to some other thing. So that is what made you happy. So returning back to self is what made you happy, which is what your state is. So that's what it is. So here, Etavan Vaikama, Shankara says, Etavan Vaikama. This is the end of desire, nothing more. Pariksha Lokantar Vichitana, see. So that's what. So this essentially this Viparita Bhavana Nivritti essentially comes out of it. So Aham Sarvada Kuttaha Chidananda Rupaha Chidananda Rupaha Chidananda Rupaha, when you understand. So you wanted to actually, you have to understand that this brings you back to this. Fulfillment of a certain desire helped you in escaping from the craving that you had, and you return back to yourself. So having returned back, you are enjoying this, and which you are enjoying even during sleep without experiencing anything. So therefore, this is your state. This has to be understood, and this is something that has to be. Nasti Akritakritena, then he says, Aham tu Nityena, Dhruvena, Achalena, Atalena, Arthena, Arthena, Tat Viparitena. So he goes, I don't want all this. Because I am the secret of the truth. And in fact, this is a way of distracting away, so which has been understood by people over ages. It is not something. Aham Yenali Vadami. Pratah Yetesham Savide Vyaptam. Iha Ratrau. Bahavaha Chhatraha Tatratra Adhyay Nirataha Asam. Adhya Pratah Anena Aham Itaram Santushtaha. Maya Yet Nivedita. Acharya Ravyektaha. This Bahutra Yadyapi Shastri, what is the next level? Acharya Bhartade. Parantu Kepi Acharya Bhavanti. Kevalam Patradharina Bhavanti. Atra Vidyadharina Bhavanti iti Itaram Mohuddhite Mechetaha iti Aham Yektaha Nivektaha. Tatra Adhyayanam Prati Ati Vyavastha Kata Vartade. आचार्याः बद्धकक्षा भूत्वा पाठयन्ति यूयं च पठन्ति इति महान् सन्तोषः अध्ययनेन यावान् मोदः उपलभ्यते तावान् मोदः नान्यत्र उपलभ्यते अनेन या सन्तुष्टिः भवति सा सन्तुष्टिः सर्वदा अन्यत्र नोपलभ्या इदानीं यदि नाधीयते तर्हि कालान्तरे नैव भवितुम् अतः ये तत्र अध्यापकत्वेन अन्यत्र संस्थासु नियुक्ताः वर्तन्ते ते यदा अध्ययनं कर्तव्यं तदा न कृतवन्तः इति हेतुना इदानीं कर्तुम् अशक्ताः सन्तः अध्यापयितुम् अशक्ताः अपि भवन्ति। अतः इदानीम् अस्माभिः सर्वैः सम्यक् अध्येतव्यं। सर्वा व्यवस्था अत्र कल्पिता वर्तते। एतादृशसन्निवेशः नान्यत्र उपलभ्यते। अस्यां संस्थायां यतः एते सन्यासिनः वर्तन्ते वर्तन्ते ते नियमेन स्वीयम् आचारम् अनुतिष्ठन्ति तेन च भवतां संस्कारः लब्धः इति अहं भावये। इतरां सन्तुष्टः प्रसङ्गात् एतदपि कथयामि। अन्तरान्तरा भवतापि आगन्तव्यम्। शान्तोदान्तः उपनिषदिषु श्रद्धावितः
श्रद्धावन्तः इति उक्तं खलु तत्र श्रद्धा इत्युक्तौ तत्र शास्त्राध्ययने श्रद्धा सर्वत्र अपेक्षिता वर्तते श्रद्धावन्तः समाहितो भूत्वा आत्मन्येवात्मानं ये दृष्टे श्रद्धा एतेन रामानुजोक्तार्थः श्रुत्यनुग्रहाभावात् अदुष्टः इदानीं पश्यतु श्रुतिः किं कथयति श्रद्धायुक्तः समाहितो भूत्वा आत्मन्येवात्मानं पश्येत् कथयति तथा च तत्र यत् ब्रह्मज्ञानार्थम् अपेक्षितः कर्मः अयं भवति न तु अन्यत् तथा तादृशस्थितिः क्वचिदपि नोपलभ्यते इति कृत्वा श्रुत्यनुग्रहोऽपि वर्तते युक्त्यनुग्रहोऽपि वर्तते इति कृत्वा अथशब्दार्थः साधनचतुष्टयमेव बोधयति इति ग्राह्यम् इति इदानीं सारांशम् कृत्वा छात्राः अग्रे पर्यायः सर्वे सन्तु सर्वे पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्ण